गुरुर्विष्णु गुरुर्दैवो महेश्वराः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीगुरुभ्यो नमः। श्रीकुलदेवतायै नमः। श्री अक्कलकोटनिवासी पूर्णदत्तावतार दिगंबर्यतिवर स्वामिराजाय नमः। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं धन्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरु तन्नमामि। ॐ रक्ताङ्गं रक्तवर्णपद्मनेत्रस्वास्यवदनं कण्ठाटोपीचमाला दण्डकमण्डलुधरकटाङ्कररक्षक त्रैगुण्यरहित त्रैलोक्यपालक विश्वनायक भक्तवत्सल कलियुगे श्री स्वामी समर्थावतारधारक पाहि मां पाहि मां पाहि मां। आता करूया प्रार्थना। जय जयाजी अघरणा परात्परा कैवल सदना ब्रह्मानंदा यतिवर्या। जय जयाजी पुराणपुरुषा लोकपाला सर्वेशा अनंत ब्रह्मांडाधीशा वेदवंद्या जगद्गुरु सुखधाम निवासिया सर्वसाक्षी करुणालया भक्तजनताराय अनंतरूपे नटलासी। तू अग्नि तू पवन तू आकाश तू जीवन तू वसुंधरा पूर्ण चंद्र सूर्य तू तपै तू विष्णु आणि शंकर तू विधाता तू इंद्र अष्टदिक्पालादी समग्र तूच रूपे नटलासी। कर्ता आणि करविता तू छवी आणि होता दाता आणि देवविता तूच समर्था निष्ठये जंगमाणी स्थिर तूच व्यापिले समग्र तुझ लागी आदिमध्याग्र कोठे नसे पाहता। असोनिया निर्गुण रूपे नटलासी सगुण ज्ञाता आणि ज्ञान तूच एक विश्वेशा। वेदांचाही तर्कचाच रे शास्त्रातेही नावरे विष्णू शंकरे कसरे कुंठित झाले सर्वैही। मी केवळ अल्पमती करू केवी आपली स्तुती सहस्रमुखै निश्चिती शिनला ख्याती वर्णिता। दृढ ठेविला चरणी माथा रक्षावे मदसी समर्था कृपा कटाक्ष दीनानाथा दासाकडे पाहावे। आता युतिकी प्रार्थना अणावी जे आपल्या मना कृपा समुद्रिया मीना आश्रय देई जय सदैव। पापतापणी दैन्य सर्वदावो निरसोन इहलोकी सौख्य देवन परलोक साधन करवावे। दुस्तर हा भवसागर याचे पावया पैलतीर त्वन्नामतरणी साचार प्राप्त हो मजराते। आशामणीषा तृष्णा कल्पना आणि वासना भ्रांती भुली नानान बाधत तुझ्या कृपे। किती वर्णू आपले गुण द्यावे मदसुख साधन आज्ञांतिमिर निरसोन ज्ञानार्थ हृदयी प्रकटोपै। शांतिमनी सदा वसो वृथाभिमान नसो सदा समाधान वसो तुझ्या कृपेने अंतरी। भवदुःख हे निरसो तुझ्या भजनी चित्त वसो वृथा विषयांची नसो वासना या मनाते। सदा साधू समागम तुझे भजन उत्तम तेणे व्हा सुगम दुर्गम दो भवपंथ। व्यवहारी वर्तता न पडो भ्रांती चित्ता अंगिन यावी सत्यता सत्ते विजयी सर्वदा। आप्तवर्गाचे पोषण न्यायमार्गावलंबन युतके द्यावे वरदान कृपा करुणी समर्था। असोनिया संसारात प्राशीण तव नाममृत प्रपंच आणि परमार्थ तेणे सुगम मदलागी। कर्ता आणि करविता तूच एक स्वामीनाथा माझी आठाई वार्ता मी पणाची नसेची। आता आपल्याला रुद्राध्याय घ्यायचा आहे। ध्यान ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमर्वराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणे व्याघ्रकृतिं वसानं विश्वाध्यं विश्ववन्ध्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ॐ नमो भगवते रुद्राय। शांतिमंत्र। हरि ओम। एडा देवर्हरमनयज्ञनेर बृहस्पति रोक्ता मदानी शांगसी सदविश्वे देवाः सोक्त्वाचः पृथ्वीमातरमां हिं शैरमधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमति देवेभ्यो वाचमुद्या शुश्रूषेण्यं मनुष्यभ्यस्तं मा देववन्तो शोभायै पितृ अणुमदन्तु। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यां मुतते नमः। या तु इषु शिवतमा शिवं बभूते धनोः शिवा श्रवया तव तया न रुद्रमुडय। या ते रुद्र शिवा तनुर्घोरा पापकाशिनी तया नस्तनुवा शन्तमया गिरिशन्ता विचाकशिः। यामीशुं गिरिशन्तहस्तविवर्षस्तवे शिवां गिरिततां कुरु मां ह्यूसिं पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा न श्रमिच्यत यक्षं सुमना असत् अद्य ओचति वक्ता प्रथमो दिव्यो विशक अहिंगष्ट सर्वा जम्बयनत् सर्वाशुतधान्यः असो यस्ताम्रो अरुण उत बभ्रु सुमङ्गलाः हे चेमां रुद्रा अभितु दिक्षु श्रिता सहस्रशो वैशाङ्गहेडेमहे असो यो वसर्पति नीलगिरिवो विलोहिताः उतैनं गोप अदृशन्न दुषन्नोदहर्यः उतैनं विश्वा भूतानि सदृष्टमृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मृडुषे अथो य अस्य सत्त्वानो हत्यभ्यं करं नमः प्रमुच धनवनसत्त्वमुभयोरार्त्नीयोर्जां याशते हस्त ईशवपराता भगववप अवतत्य धनुस्त्वं सहस्राक्षशते शुधे निशीर्य शल्यानां मुखा शिवो न सुमना भव बीजं धनुकपर्दिलो विशल्लो बाणमं गौत अनेशन्न शैशवरस्य निसङ्गतिः याति हेतिर्मृष्टमहस्ते बभूते धनुः तया अस्मान् विश्वतसत्त्वमयक्षमय परिभुज नमस्ते अस्त्वायुधाया नातताय धृष्णवे उभाभ्यां मुतति नमो बाहुभ्यां तव धन्वने परीते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो यो इषुधस्त्वारे अस्मिन्न गेहीतम नमो हिरण्यवहवे सेनानि दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशभ्य पशूनां पतये नमो नमः द्विषिमथे पथिनां पतये नमो नमः बभ्लुषाय विव्याधिने अन्नानां पतये नमो नमो हरिकेशाय उपतिने पुष्टणां पतये नमो नमो भवस्य हत्तै जगतां पतये नमो नमो रुद्राय तताविणे क्षेत्रणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षणां पतये नमो नमो भुवन्तये वारिवस्कृतौषधीनां पतये नमो नमो उच्चैर्घोषया क्रन्दते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिनाव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण ईशुदेमते तस्करणां पतये नमो नमो वञ्चते परिवञ्चते स्थायुनां पतये नमो नमो निचरवे परिचरायारण्यानां पतये नमो नमः शुक्राविभ्यो जिङ्गः सद्भ्यो मुष्टतां पतये नमो नमो असिमद्भ्यो नक्तं चरद्भ्यः प्रकृतानां पतये नमो नमो उष्णीषणे गिरिचराय कुलुचानां पतये नमो नमैषुमद्भ्यो धन्वाभिभ्यष्टवो नमो नमातन्वानेभ्य प्रतिददानेभ्यष्टवो नमो नमायच्छद्भ्यो विसृजदभ्यष्टवो नमो नमो असद्भ्यो विद्यभ्यष्टवो नमो नमः आसीनेभ्यो शयानेभ्यष्टवो नमो नमः स्वपद्भ्यो जाग्रदभ्यष्टवो नमो नमः तिष्ठद्भ्यो धावदभ्यष्टवो नमो नमः सभाभ्यो सभापतिभ्यष्टवो नमो नमो अश्वभ्यो अश्वपतिभ्यष्टवो नमो नमः व्याधिनिभ्य विवधन्तिभ्यष्टवो नमो नमो गुणाभ्यस्पृहतिभ्यष्टवो नमो नमो घृत्सभ्यो घृत्सपतिभ्यष्टवो नमो नमो व्रातेभ्यो व्रातपतिभ्यष्टवो नमो नमो गणेभ्यो गणपतिभ्यष्टवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यष्टवो नमो नमो महद्भ्य क्षुल्लकेभ्यष्टवो नमो नमो रथिभ्यो अरथेभ्यष्टवो नमो नमो रथेभ्यो रथपतिभ्यष्टवो नमो नमः सेनाभ्य सेनानिभ्यष्टवो नमो नमो क्षत्रुभ्य संग्रहितृभ्यष्टवो नमो नमः तक्षभ्यो रथकारेभ्यष्टवो नमो नमः कुलालेभ्यो करमारेभ्यष्टवो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यष्टवो नमो नमः ईशुकृद्भ्यो धन्मकृद्भ्यष्टवो नमो नमः मृगव्यभ्य श्वनिभ्यष्टवो नमो नमः श्वभ्य श्वपतिभ्यष्टवो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमः नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमः गिरीशाय च शिपिभिष्टाय च नमः मृडुष्टमाय चेषुमते च नमः ह्रस्वाय च वामनाय च नमः बृहते च वर्षीयसे च नमः वृद्धाय च समृध्वने च नमः अग्र्याय च प्रथमाय च नमः आश्वे चाजिराय च नमः शीघ्रियाय च शिभ्याय च नमः ऊर्म्याय च अवसन्याय च। नमः स्रोतस्याय च द्वीप्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमः मध्यमाय चापगल्भाय च नमः जघन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिसर्याय च नमः याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय चावसन्याय च नमः वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चावभिनन्दते च नमः वर्मिणे च वरुथिने च नमः बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमः दुनन्दुभ्याय चानन्याय च नमः घृष्णवे च प्रमुषाय च नमः दूताय च प्रहिताय च नमः निषङ्गणे चेषुदिमते च नमः तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्मने च नमः स्तुत्याय च पथ्याय च नमः काट्याय च निप्याय च नमः शुद्ध्याय च सरस्याय च नमः नाद्याय च वैशन्त्याय च नमः कुप्याय चावट्याय च नमः वर्षाय च चावर्षाय च नमः मेघ्याय च विद्युत्याय च नमः इघ्रियाय चातप्याय च नमः वात्याय च रेश्म्याय च नमः वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रेवधाय च दुरेवधाय च नमः हन्त्रे च हनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थाय च कुल्याय च नमः पार्याय चावर्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय चालध्याय च नमः शष्प्याय च फेन्याय च नमः सिकत्याय च प्रबाह्याय च नमः इरिण्याय च प्रपथ्याय च नमः कीशिल्याय च क्षयणाय च नमः कपर्दिने च पुलस्तै च नमः गोष्ठ्याय च गृह्याय च नमः स्थल्प्याय च गेह्याय च नमः काट्याय च गभरेष्ठाय च नमः हृदयाय च निमेष्प्याय च नमः पांसम्याय च रजस्याय च नमः शुष्काय च हरित्याय च नमः लोप्याय चोलप्याय च नमः ऊर्व्याय च सुर्म्याय च नमः पर्ण्याय च प्रणशध्याय च नमः अपूर्गमणाय च अभिघ्नतै च नमः अक्षिदतै च प्रक्षिदतै च नमः वक्किरिकेभ्यो देवानां हृदयेभ्यो नमः वीक्षणकेभ्यो नमः विच्छिन्मत्केभ्यो नमः अनिहृतेभ्यो नमामिवत्केभ्यः। द्रापे अन्धसस्पते दरिद्रनीललोहित एषां पुरुषणामेषां पशुनामाभेरमारुम एषां किञ्चिनाम मत या ते रुद्रशिवा तनुः शिवा विश्वा भेषजी शिवा रुद्रस्य भेषजी तया नु मृडजिवसे इमं रुद्राय तवसे कपर्दिने क्ष्वैदिराय प्रभ्रामहे मतिं यथा न शमसद्वीपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रतनुमयस्कृति क्ष्वैदिराय नमसा विधेमते यष्टं च यष्टमनुराय च पिता तदशामतवरुद्रप्रणितो मानुमहन्तमुत मानुअर्भकं मानवुक्षन्तमुत मानवुक्षितं मानवधीपितरं मोतमात्रं प्रियामनस्तन्वरुद्ररिरिषाः मानस्तोके तन्यमानायुषमानुघोषमानोऽश्वेषुरिरिषाः वीरान्मानुरुद्रभामितवधिरविषमन्तो नमसा विधेमते अराप्ते गोघ्न उत पुरुषग्ने क्ष्वैदिराय सुमनमस्मते अस्तु रक्षाचनोदिचतय भ्रूयदाचन शर्म यश द्विर्वरः स्तुहि श्रुतं गर्तसदं युवानं मृगं न भीममुपत्नु मृगं मृडाचरित्रे रुद्रस्तमानो अन्यं ते अस्मनि पन्तु सेनाः परिणो रुद्रस्य हि तिरुणक्तु परित्वैषस्य दुर्मतिरिघायोः अवस्थिरा मगवद्भुस्तुनश्मिणवस्तोकायतन्याय मृडय मृडुष्टव शिवतम शिवो न सुमना भव परमे वृक्षायुधं निधाय कृत्तिं वसान आचरपिनाकं बिभृदागुहि विकृतविलोहित नमस्ते अस्तु भगवाः यास्तैः सहस्रेतो यो अन्यमस्मनि पुन्तुताः सहस्राणि सहस्रदा भवोस्तव हेतयाः तासामीशानो भगवपराचिना मुखाकृति सहस्राणि सहस्रशरुद्रादिभूम्यां तेषौङ्गसहस्रोजनवे धन्वानि तन्मसि अस्मिन् हत्रणन्तरिक्षे भवाधि तेषौङ्गसहस्रोजनवे धन्वानि तन्मसि नीलग्रीवा क्षितिकण्ठा शर्वादक्षमाचराः तेषौङ्गसहस्रोजनवे धन्वानि तन्मसि नीलग्रीवा क्षितिकण्ठा दिवारुद्रोपश्रिताः तेषौङ्गसहस्रोजनवे धन्वानि तन्मसि ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः तेषौङ्गसहस्रोजनवे धन्वानि तन्मसि ये भूतानामधिपतिविशिखांसकपर्दिनाः तेषौङ्गसहस्रोजनवे धन्वानि तन्मसि ये अन्येषु विवधन्ति पात्रेषु पिबतो जनान्। तेषोऽङ्ग सहस्रजनवे धन्वानि तन्मसि हे पथां पतिरक्षय हेलवृदाय विदुदाः तेषोऽङ्ग सहस्रजनवे धन्वानि तन्मसि ये तीर्थानि प्रचरन्ति शुक्रावन्तो निषङ्गणाः तेषोऽङ्ग सहस्रजनवे धन्वानि तन्मसि एतावन्तष्ट भूयांग षष्टदिशो रुद्रावितस्थिरे तेषोऽङ्ग सहस्रजनवे धन्वानि तन्मसि नमो रुद्रभ्यो ये पृथ्व्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातवर्षमिश्वस्तेभ्यो दश प्राचिरदश दक्षिणादश प्रतिचिरदश दिचिरदशोर्ध्वास्तेभ्यो नमस्ते मृडयन्तु तय्यं दिश्मो यष्टं नु दृष्टितं भोजम्बे ददामि। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीय मामृतात्। ॐ आगना विष्णु सजोषसेमा वर्धन्तु वां गिराः धुम्नैर्वाजैभिरागतम्। ॐ वाजष्टमे प्रसवष्टमे प्रयतिष्टमे प्रसतिष्टमे धीतिष्टमे क्रतुष्टमे स्वरष्टमे श्लोकष्टमे श्रावष्टमे श्रुतिष्टमे ज्योतिष्टमे सुवष्टमे प्राणष्टमे अपानष्टमे व्यानष्टमे असुष्टमे चित्तं च मे अदितं च मे वाक् च मे मनश्च मे चक्षुष्ट मे श्रोत्रं च मे दक्षष्ट मे बलं च मे ओजष्ट मे सहष्ट मे आयुष्ट मे जरा च मे आत्मा च मे तनुष्ट मे शर्म च मे वर्म च मे अंगानि च मे अस्थानि च मे परुषी च मे शरीराणि च मे ज्येष्ठं च मे अधिपत्यं च मे मनुष्ट मे भामष्ट मे मष्ट मे अभं च मे येमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विशिष्ट मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेदं च मे भूतं च मे भविष्यश्च मे सुगं च मे सुपथं च मे वृद्धं च मे वृद्धिश्च मे कृप्तं च मे कृप्तिश्च मे मतिश्च मे सुमतिश्च मे शं च मे मयश्च मे प्रियं च मे अनुकामश्च मे कामश्च मे स्वमनसश्च मे भद्रं च मे श्रेयश्च मे वसश्च मे यशश्च मे भगश्च मे द्रुणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे वृतिश्च मे विश्वं च मे महश्च मे समीष्ट मे ज्ञात्रं च मे सुष्ट मे प्रसुष्ट मे शिरं च मे लयश्च मे ऋतं च मे अमृतं च मे यक्ष्मं च मे अनामयश्च मे जीवातुष्ट मे दीर्घायुत्वं च मे अनमित्रं च मे अभयं च मे सुगं च मे शयनं च मे शोषा च मे सुदिनं च मे वृक् च मे सुनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सद्गिश्च मे सपितिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मे औद्विधं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभू च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे अक्षतिश्च मे कुयवाश्च मे अन्नं च मे अक्षुश्च मे व्रिययश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुदगाश्च मे हलवाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गश्च मे अणवश्च मे श्यामकाश्च मे निवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च मे आपश्च मे विरुदश्च मे औषधयश्च मे पृष्ठपचं च मे अपृष्ठपचं च मे ग्रामाश्च मे पशवरण्याश्यज्ञेन कल्पतां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्मश्च मे शक्तिश्च मे अर्थश्च मे हेमश्च मे इतिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविताश्च मे इन्द्रश्च मे सरस्वतीश्च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे अश्नौश्च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथ्वी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे। धष्टम इंद्राष्टमे दिशाष्टम इंद्राष्टमे मूर्धाचम इंद्राष्टमे प्रजापतिष्टम इंद्राष्टमे षोष्टमे रश्मिष्टमे अदावष्टमे अदपतिष्टम उपांशुष्टमे अंतर्यामष्टम ऐन्द्रावायवष्टमे मैत्रावरुणाष्टम आश्विनाष्टमे प्रतिप्रस्थानष्टमे शुक्राष्टमे मंथीचम आगिरणाष्टमे वैश्वदेवाष्टमे ध्रुवाष्टमे वैश्वानराष्टम ऋतुग्राहाष्टमे अतिग्राहाष्टम ऐन्द्रागनाष्टमे वैश्वदेवाष्टमे मरुद्वितीयाष्टमे माहेन्द्राष्टम आदित्याष्टमे सावित्राष्टमे सारस्वताष्टमे पौष्णाष्टमे पात्निवताष्टमे हरियोजनाष्टमे इदमाष्टमे बहिरिष्टमे वेदिष्टमे देष्णीयाष्टमे त्रोचाष्टमे चमसाष्टमे ग्रावणाष्टमे स्वरवाष्टम उपरवाष्टमे दिशवणेचमे द्रोणकलशाष्टमे वायव्यानीचमे कुतभृष्टं चम अदवनीयष्टम आग्निध्रं च मे हविर्ध्रानं च मे गृहाष्टमे सदष्टमे पुरडाशाष्टमे पचताष्टमे अवभृतष्टमे स्वगाकारष्टमे अग्निष्टमे घर्मष्टमे अर्काष्टमे सूर्याष्टमे प्राणाष्टमे अश्वमेधाष्टमे पृथ्वीचमे अदितिष्टमे धीतिष्टमे धौष्टमे शक्रिगुलोदिषष्टमे यज्ञेन कल्पतामृक्चमे सामष्टमे स्तोमष्टमे यजुष्टमे दीक्षाचमे तपष्टम ऋतुष्टमे व्रतं च मे अहोरात्र्योर्वृष्टा बृहन्तथन्तरे च मे यज्ञेन कल्पिताम् गर्भाष्टमे वत्साष्टमे त्रविष्टमे त्रवीचमे द्वित्यवाटचमे द्वित्योहीचमे पञ्चाविष्टमे पञ्चावीचमे त्रिवत्साष्टमे त्रिवत्साचमे तुर्यवाटचमे तुर्योहीचमे षष्ठवाचमे षष्ठोहीचम वक्षाचमे वशाचम वृषभाष्टमे वेहञ्चमे अङ्गवाञ्चमे धेनुष्टम आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एकाचमे त्रिस्रष्टमे पञ्चचमे सप्तचमे नवचम एकादशचमे त्रयोदशचमे पञ्चदशचमे सप्तदशचमे नवदशचम एकविंशतिष्टमे त्रयविंशतिष्टमे पञ्चविंशतिष्टमे सप्तविंशतिष्टमे नवविंशतिष्टम एकत्रिंशष्टमे त्रयस्त्रिंशष्टमे चतस्रष्टमे अष्टोचमे द्वादशचमे षोडशचमे विंशतिष्टमे चतुर्विंशतिष्टमे अष्टाविंशतिष्टमे द्वात्रिंशष्टमे षट्त्रिंशष्टमे चत्वारिंशष्टमे चतुश्चत्वारिंशष्टमे अष्टचत्वारिंशष्टमे वाजष्टप्रसवश्चापि जष्टकृतुष्ट सुवश्च मूर्धा च व्यष्टियञ्छान्त्ययनश्छान्तश्च भुवनश्च भुवनश्चाधिपतिश्च। हरि ओम। इडादेवरोर्मनयज्ञनिर्बृहस्पतिरुक्तामदानि शंसिषत् विश्वे देवाः सूक्तवाचः पृथ्वीमातर्मां हिंसिर्मधुमनिष्यै मधुजनिष्यै मधुवक्ष्यामि मधुवदिष्यामि मधुमतिं देवेभ्यो वाचमुद्या शुश्रूषेण्यां मनुष्यभ्यस्तं मा देववन्तो शोभायै पितॄन्मदन्तो। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। मौलो चन्द्रदलं गले च गरलं जूटे च गङ्गाजलं व्यालं वक्षसि चानलं च नयने शूलं कपालं करे वामाङ्गे दधतं नमामि सततं प्रालेयशैलात्मजां भक्तक्लेशहरं हरं स्मरहरं कर्पूरगौरं परम्। श्री स्वामी समर्थ। अथ शिवमहिम्न स्तोत्रम्। पुष्पदन्त उवाच। महिम्नः पारं ते परमविदुषो यदसदृशीं स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरम्। अथावाच सर्वं स्वमतिपरिणामावधिगृणन् ममाप्येष स्तोत्रे हरनिरपवाद परिकरम् अतीत पन्थानं तव च महिमावान् मनसयो रतद्व्यारुत्यायं चकितमभिधत्ते श्रुतिरपि सकस्य स्तोतव्यं कतिविधगुणकस्य विषयं पदे त्वर्वाचीनिं पतति नमण कस्य न वचम्। मधुस्फीता वाचं परममृतं निर्मितवतं स्तवं ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदं मम त्वेतां वाणीं गुणकथनपुण्येन भवतं पुनामित्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसितम्। तवैश्वर्यं यत्तच् जगदुदयरक्षा प्रलयकृत् त्रयीवस्तु व्यस्तं तिसृषु गुणभिन्नासु तनुषु अभव्याणामस्मिन् वरदरमणीयामरमणिं विहन्तुं व्याक्रोशिं विदधत इहैके जडधियम्। किमीहं किं कायं स खलु किमुपायस्त्रिभुवनं किमाधारो धातां सृजति किमुपादान इति च अतर्केश्वर्ये त्वय्यनवसरदुस्तो हतधियं कुतर्कोऽयं कांश्चिन् मुखरयति मोहाय जगतम्। अजन्मानो लोकं किमवयववन्तोऽपि जगतम् अधिष्ठातारं किं भवविधिरनादृत्य भवतिम् अनीशो वा कुर्याद् भुवनजननेक परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरत इमिम्। त्रयी साङ्ख्यं योगं पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थानिं परमिदमदपथ्यमिति च रुचीनां वैचित्र्यादृजुकुटिलनानापथजुषां तृणामेको गम्यस्त्वमसि पयसा मर्णव इव। मुमोक्ष खट्वाङ्गं परशुरजिनं भस्मफणिनं कपालं चेतीयत् तव वरदतन्त्रोपकरणं सुरास्तां तां वृद्धिं ददति च भवद्भ्रूप्रणहितं न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो ध्रौव्याध्रौव्यं जगति गदति व्यस्तविषयं समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इवं स्तुवं जिह्वे त्वां न खलु ननु दुष्टा मुखरतम्। तवैश्वर्यं यत्नाद् यदुपरविरेञ्चेरहरिरधं परिच्छेतुं यातां वनलमणलस्कन्दवपुषं ततो भक्तिश्रद्धां भरगुरुगृणद्भ्यां गिरिशयत् स्वयं तास्ते ताभ्यां तव किमनुरुत्तीर्णफलतिम्। अयत्नादापाद्यं त्रिभुवनमवैरं व्यतिकरं दशाशो यद्बाहुं न भृतरनकण्डूपरवशन् शिरःपद्मश्रेणीं रचितचरणाम्भोरुहबलें स्थिरायास्त्वद्भक्तिं त्रिपुरहरवी स्फुरजितमिदम् अमूषत्वत्सेवां समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतम् अलभ्या पाताले प्यलसचलिताङ्गुष्ठशिरसिं प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मिहति खलम्। यद्रुध्रिं सुप्त्राम्नुं वरद परमोच्चैरपि सतीम् अधश्चक्रे बाणं परिजनविधेयस्त्रिभुवनं नतश्चित्रं तस्मिन् वरिवसितरे त्वच्चरणयोर्न कस्याप्युन्नत्वयि भवति शिरसत्वय्यवनतिम्। अकाण्ड ब्रह्माण्डं क्षयचकितदेवासुरकृपां विधेयस्यासिद्यं श्रीनयनविषं संहतवतं सकल्माषकण्ठे तव न कुरुतेन श्रियमहुं विकारोऽपि श्लाघ्यो भुवनभयभङ्गौ व्यसनिनम्। असिद्धार्था नैवं क्वचिदपि सदेवासुरनरें निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखं सपश्यन्निशत्वामितरसुरसाधारणमभूत् स्मरस्मर्तव्यात्मा न हि वशिषुपथ्यः परिभवम्। महीपादाघातात् व्रजति सहसा संशयपदं पदं विष्णुर्भ्राम्यद् भुजपरिघरुग्णग्रहगणं मुहुर्दौ स्तम्यात् यनिभृतजटाताडिततटां जगद्राक्षायै त्वं नटसि ननु वामैव विभुतम्। वियद्व्यापीतारां गणगुणितफेनोद्गमरुचिं प्रवाहो वाराम्यं पृषतलगदृष्टशिरसि ते जगद्वीपाकारं जलधिवलयन्तेन कृतमिं त्वयैन्नैवोन्नेयं धृतमहिमदिव्यं तव वपुम्। रथक्षोणीयन्तां शतधुतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिशर इति दिधशोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिर्विधेयै क्रीडन्त्यो न खलु परतन्त्रा प्रबुधियम्। हरीस्ते साहस्रं कमलबलिमाधाय पदयोर्यदेकोणे तस्मिन् निजमुदहरं नेत्रकमलं गतो भक्त्युरुद्रेकं परिणतिमसौ चक्रवपुषां त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतम्। क्रतौ सुप्ते जाग्रत् त्वमसि फलयोगे क्रतुमतं क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृतिम् असत्त्वं सम्प्रेक्ष्यं क्रतुषु फलदानो प्रतिभुवं श्रुतो श्रद्धां बद्ध्वा दृढपरिकर कर्म सुजनम्। क्रियादक्षो दक्षं क्रतुपतिरधीशस्तनुभृतां ऋषीणां मार्वीज्यं शरणदसदस्यासुरगणां क्रतुभ्रेष्वस्वत्तं क्रतुफलविधानं व्यसनिनो ध्रुवं कर्तुश्रद्धां विधुरमभिचाराय हिमखाम्। प्रजानाथं नाथं प्रसभमभिकं स्वां दुहितरं गतं रोहिद्भूतां रिरमैषु मृषस्य वपुषां धनुष्पाणिर्यातं दिवमपि सपत्राकृतममुं त्रसन्त्यं तेऽद्यापि त्वजति न मृगौ व्याधरभसम्। स्वलावण्यासंशां धृतधनुषमहनाय तृणवत् पुरप्लुष्टं दृष्ट्वा पुरमथन पुष्पायुधमपि यदि स्त्रैणं देवीं यमनिरतदेहार्धघटनात् अवैति त्वामद्वां बत वरदमुग्धायुवतयम्। श्मशानेष्वा क्रीडां स्मरहरपिशाचासहचरां चिताभस्मालेपं स्रगपितृकरोटिपरिकरम् अमङ्गल्यं शीलं तव भवतु नामैवमखिलं तथापि स्मर्तॄणां वरद परमं मङ्गलमसिम्। मनः प्रत्यक्चित्तिं सविधमवधायातमरुतं प्रदुष्यद्रोमाणं प्रमदसलिलात् सङ्गीतदृशं यदालोक्याह्लादं हृदयमणिमजामृतमयीं दधत्यन्तस्तत्त्वं किमपि यमिनस्तत्किल भवान्। त्वमार्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवहं स्वमापस्त्वं व्योमं त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरं न विद्मस्तत्तत्त्वं वयमिह तु यत्त्वं न भवसि। त्रयीतिस्त्रोरुक्तिं त्रिभुवनमथो त्रीनपि सुरान् अकारार्दैर्वर्णैं श्रीभिरभिदधत्तीर्णविकृतिं दुरीयन्ते धाम ध्वनिभिरवरुन्धानमनुभिं समस्तं व्यस्तं त्वां शरणद गृणात्योमिति परम्। भव शर्वो रुद्रं पशुपतिरथोग्रसह महान् तथा भीमेशाणां द्वितीयदभिधानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देव श्रुतिरपि प्रियायास्मै धाम्नि प्रवहित नमस्योऽस्मि भवतीम्। नमो निदिष्ठायं प्रियदवदविष्ठाय च नमो नमक्षोदिष्ठायं स्मरहरमहीष्ठाय च नमः। नमो वर्षिष्ठायं त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति शर्वाय च नमः। बहलरजसे विश्वोत्पत्तो भवाय नमो नमः। प्रबलतंसे तत्संहारे हराय नमो नमः। जनसुखकृते सत्त्वोद्रिक्तो मृडाय नमो नमः। प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः। कृशपरिणति चेत क्लेशवशं क्वचेदम् क्वच तव गुणसीमोल्लङ्घिनी शश्वरुद्धिः इति चकितममण्डीकृत्य मां भक्तिराधान् वरदचरणयोस्ते वाक्यपुष्पोपहारम्। असति गिरिसमं स्यात् कञ्जलं सिन्धुपात्रे सुरतरुवर्षाखा पत्रमुर्वीं लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं नयाति। असुरसुरमुनीन्द्रैर्चितसेन्दुमौले ग्रथितगुणमहिम्नो निर्गुणेशेश्वरस्य सकलगुणवरिष्ठपुष्पदन्ताभिधानो रुचिर्मलगृहृत्तैः स्तोत्रमेतच्चकारम्। अहरहरनवद्यं धुर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यहं स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायु पुत्रवान् कीर्तिमांश्च। महेशाना परो देवो महिम्नो न परा स्तुतिः अघोरान्ना परो मन्त्रो नास्ति तत्त्वं गुरो परम्। दीक्षादानं तपस्तीर्थं ज्ञानं यागादिका क्रियाः महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशीम्। कुसुमदशननामा सर्वगन्धर्वराज शिशुशशिधरमौलेर्देवदेवस्य दासः सखलु निजमहिम्नो भ्रष्ट एवाशरोषात् स्तवनमिदमकार्षीत् दिव्य दिव्यं महिम्नः। सुरवरमुनिपूज्यं स्वर्गमोक्षेकहेतुं पठति यदि मनुष्य प्राञ्जलिर्नान्यचेतः व्रजति शिवसमीपं किन्नरैस्तूयमानहं स्तवनमिदमोघं पुष्पदन्तप्रणीतम्। आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनोप्यम्यं मनोहारि शिवमीश्वरं वर्णनम्। इत्येषा वाङ्मयी पूजां श्रीमच्छङ्करपादयो अर्पिता तेन देवेश प्रियतां मे सदाशिवहम्। तव तत्त्वं न जानामि कीदृशोऽसि महेश्वरं यादृशोऽसि महादेव तादृशाय नमो नमः। एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तं शिवलोके महीयते। श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रणीतो भवति भूतपतिर्महेशः। इति श्रीपुष्पदन्तविरचितं श्रीमहिमस्तोत्रं सम्पूर्णम्। नमामि शमेशाननिर्वाणरूपं विभुं व्यापकं ब्रह्मवेदस्वरूपं निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेऽहं। निराकारमोङ्कारमूलं तुरीयं गिराज्ञानगोतीतमीशं गिरीशं करालं महाकालकालं कृपालं गुणागारसंसारपारं नतोऽहं। तुषाराद्रिसङ्काशगौरं गभीरं मनोभूतकोटिप्रभाषी शरीरं स्फुरन्मौलिकल्लोलिनी चारुगङ्गा लसद्भालबालेन्दुकण्ठे भुजङ्गा चलत्कुण्डलं भ्रुं सुनेत्रं विशालं प्रसन्नाननं नीलकण्ठं दयालं मृगाधीशचर्माम्बरं मुण्डमालं प्रियं शङ्करं सर्वनाथं भजामि। प्रचण्डं प्रकष्टं प्रगल्भं परेशम् अखण्डम् अजं भानुकोटिप्रकाशं त्रयशूलनिर्मूलनं शूलपाणि भजेऽहं भवानीपतिं भावगम्यं। कलातीतकल्याणकल्पान्तकारी सदा सज्जनानन्ददाता पुरारी चिदानन्दसन्दोहमोहापहारी प्रसीद प्रसीद प्रभो मन्मथारी नयावाधुमानाथपादारविन्दं भजन्ति हलोके परे वा नराणां न तावत् सुखं शान्तिसन्तापनाशं प्रसीद प्रभो सर्वभूताधिवासं न जानामि योगं जपं नैव पूजां नतोऽहं सदा सर्वदा शम्भुतुभ्यं जराजन्मदुःखोगतातप्यमानं प्रभो पाहि आपन्नमामेष शम्भो। ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। देवमुनिप्रवरार्चितलिङ्गं कामदहं करुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गं अष्टदरिद्रविनाशितलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। लिङ्गालिङ्गसुखदायकलिङ्गं। अष्टकम् इदं पुण्यं यः पठेत शिवसन्निधौ शिवलोकं वाप्नोति शिवेन सह मोदते। श्री शिव अष्टोत्तरशतनामावली। ओम शिवाय नमः। ओम महेश्वराय नमः। ओम शंभवे नमः। ओम पिनाकिने नमः। ओम शशिशेखराय नमः। ओम वामदेवाय नमः। ओम विरूपाक्षाय नमः। ओम कपर्दिने नमः। ओम नीललोहिताय नमः। ओम शंकराय नमः। ओम शूलपाणये नमः। ओम खट्वांगिने नमः। ओम विष्णुवल्लभाय नमः। ओम शिपिविष्टाय नमः। ओम अंबिकानाथाय नमः। ओम नीलकंठाय नमः। ओम भक्तवत्सलाय नमः। ओम भवाय नमः। ओम शर्वाय नमः। ओम त्रिलोकेशाय नमः। ओम शितिकंठाय नमः। ओम शिवप्रियाय नमः। ओम उग्राय नमः। ओम सर्वेश्वराय नमः। ओम कामरे नमः। ओम अंधकासुरसूदनाय नमः। ओम गंगाधराय नमः। ओम ललाटाक्षाय नमः। ओम कालकालाय नमः। ओम कृपानिधे नमः। ओम भीमाय नमः। ओम परशुहस्ताय नमः। ओम मृगपाणये नमः। ओम जटाधराय नमः। ओम कैलासवासिने नमः। ओम कवचिने नमः। ओम कठोराय नमः। ओम त्रिपुरकांताय नमः। ओम वृषकाय नमः। ओम वृषभरूढाय नमः। ओम भस्मोद्युलितविग्रहाय नमः। ओम सामप्रियाय नमः। ओम स्वरमयाय नमः। ओम त्रयमूर्तये नमः। ओम मणीश्वराय नमः। ओम सर्वज्ञाय नमः। ओम परमात्मने नमः। ओम सोमसूर्यकिलोचनाय नमः। ओम हविषे नमः। ओम यज्ञमयाय नमः। ओम सोमाय नमः। ओम पंचवक्त्राय नमः। ओम सदाशिवाय नमः। ओम विश्वेश्वराय नमः। ओम वीरभद्राय नमः। ओम गणानाथाय नमः। ओम प्रजापतये नमः। ओम हिरण्यरेतसे नमः। ओम दुरिशाय नमः। ओम गिरिशाय नमः। ओम भालचंद्राय नमः। ओम अनघाय नमः। ओम भुजंगभूषणाय नमः। ओम भर्गाय नमः। ओम गिरिधन्वने नमः। ओम गिरिप्रियाय नमः। ओम कृतिवासिसे नमः। ओम पुरार्तये नमः। ओम भगवते नमः। ओम प्रमथदीपाय नमः। ओम मृत्युंजयाय नमः। ओम सूक्ष्मतने नमः। ओम जगद्व्यापिने नमः। ओम जगद्गुरवे नमः। ओम व्योमकेशाय नमः। ओम महासेनजनकाय नमः। ओम चारुविक्रमाय नमः। ओम रुद्राय नमः। ओम भूतपतये नमः। ओम स्थाणवे नमः। ओम अहिर्बुध्न्याय नमः। ओम दिगंबराय नमः। ओम अष्टमूर्तये नमः। ओम अणकात्मने नमः। ओम सात्विकाय नमः। ओम शुद्धविग्रहाय नमः। ओम शाश्वताय नमः। ओम खंडपरशवे नमः। ओम अजाय नमः। ओम पाशविमोचनाय नमः। ओम मृडाय नमः। ओम पशुपतये नमः। ओम देवाय नमः। ओम महादेवाय नमः। ओम अव्याय नमः। ओम हरये नमः। ओम पुष्पदन्तभिदे नमः। ओम अव्यग्राय नमः। ॐ दक्षध्वरहराय नमः। ॐ हराय नमः। ॐ भगनेत्रभिदे नमः। ॐ अव्यक्ताय नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपदे नमः। ॐ अपवर्गप्रदाय नमः। ॐ अनन्ताय नमः। ॐ तारकाय नमः। ॐ परमेश्वराय नमः। श्री स्वामी समर्थ। श्री कालभैरवाष्टक स्तोत्र। ॐ देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वनन्मनोज्ञहेम किङ्किनीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकम् अधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाविरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदृष्टमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्नशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्गनायकं विशालकीर्तिदायकं काशिकावासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयन्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। इति श्रीमत्शङ्कराचार्यविरचितं कालभैरवाष्टकं सम्पूर्णम्।